पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह गिराजनम् ओं सम्राजं च विराजं च विश्वैर्याजनो गृहे लक्ष्मीराष्ट्रस्य यामुखे तया मासगुन्द्रयामसि मानवहिवंसैज्जातवेदो गामश्वं पुरुषं जगतु अभिप्रदग्नागहिष्यामा परिपादया त्रयत्रिंशत्कोटिदेवतास्वरूपिणी गोमात्रे नमः आनन्दनीराजनदीपं दर्शयामि नीराजनान्ते आजमनीयं समर्पयामि प्रार्थनापूर्वक नमस्कारं समर्पयामि ओं जपामङ्गेषु तिष्ठन्ति भुवनानि चतुर्दशः यस्मादस्मादिमे स्यात् अतशान्तिं प्रयच्छमे यानि कानि च पापानि जन्मान्तर्गतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवात् त्राहि मां कृपया देवा शरणागतवत्सला अन्यथा गृह्णासि त्वमीषणमात्स्मात् कारुण्यभावेन रक्ष रक्ष गोमातेश्वरी प्रदक्षिणीकृतनमस्कारान् समर्पयामि।